लक्ष्मीर्यस्य परिग्रहः कमलभूः सोऽनुर्गरुत्मान्रथः पौत्रश्चन्द्रविभूषणः सुरगुरुः शेषश्च शैयासनः ब्रह्माण्डम् वरमन्दिरम् सुरगणा यस्य प्रभोः सेवकाः सत्रैलोक्यकुटुम्बपालनपरः कुर्याद्धरिर्मङ्गलम् ब्रह्मा वायुगिरीशशेषगरुडा देवेन्द्रकामो गुरुः चन्द्रार्कौ वरुणानलौ मनुयमौ वित्तेश विघ्नेश्वरौ नासत्यौ निरृतिर्मरुद्गणयुताः पर्जन्यमित्रादयः सस्त्रीकाः सुरपुङ्गवाः प्रतिदिनम् कुर्वन्तु नो मंगलम् विश्वामित्रपराशरौर्वभृगवो गस्त्यः पुलस्त्यः क्रतुः श्रीमानत्रिमरीचिकौत्सपुलः शक्तिर्वसिष्ठोम् माण्डव्यो जमदग्निगौतमभरद्वाजादयस्तापसाः श्रीविष्णोः पदपद्मचिन्तनरताः कुर्वन्तु नो मङ्गलम् मान्धाता धाता राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नलो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्तानपादध्रुवौ इत्याद्या भुविभूभुजश्च सततम् कुर्वन्तु नो मङ्गलम् श्रीमेरुर्हिमवंश्च मन्दरगिरिः कैलासशैलस्तथा माहेन्द्रो मलयश्च विन्ध्यनिषधौ सिंहस्तथा रेवतः सह्याद्रिर्वरगन्धमादनगिरिर्मैनाकगोमन्तकौ इत्याद्या भुवि भूधराः प्रतिदिनम् कुर्वन्तु नो मङ्गलम् गङ्गा सिन्धुसरस्वती च यमुना गोदावरी नर्मदा कृष्णाभीमरथी च श्री श्रीगण्डकी गोमती कावेरी कपिलाप्रयागविनता नेत्रावतीत्यादयः नद्यः श्रीहरिपादपङ्कज भवाः कुर्वन्तु नो मङ्गलम् वेदाश्चोपनिषद्गणाश्च विविधाः साङ्गाः पुराणान्विताः वेदान्ता अपि मन्त्रतन्त्रसहितास्तर्काः स्मृतीनाम् गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणराशिकीर्तनपराः कुर्वन्तु नो मङ्गलम् आदित्यादिनवग्रहाः शुभकरा मेषादयो राशयो नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दा ऋतवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनम् कुर्वन्तु नो मङ्गलम् इत्येतद्वरमङ्गलाष्टकमिदम् श्रीराजराजेश्वरैः आख्यातम् जगतामभीष्टफलदम् सर्वाशुभध्वंसनम् माङ्गल्यादिशुभक्रियासु सततम् सन्ध्यासु वायः पठेत् धर्मार्थादिसमस्तवाञ्छितफलम् प्राप्नोत्यसौ मानवः इति श्रीराजराजेश्वरतीर्थविरचितम् मङ्गलाष्टकम्